श्री महाकालकवचं भैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलमन्त्रत्रयध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप्छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलिकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु ह्रं मेऽव्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नागलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणे स्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः संसानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति
न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भाषितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कंठगतं तस्य करस्ताः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् आदित्यहृदये स्तोत्रम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्तिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः घनवृष्टिरपां मित्रो विन्ध्यविधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः
तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्राशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृत्स्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजयश्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्नवान्। त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता व्रतस्तस्य वधे भवत्। अथ रविरविन्दरीक्ष्य रामम् उदितमनाः परमं प्रहृष्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतोऽपि वस्त्वरेति। श्रीमहाकालकवचम्। भैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकम्। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्याति गुह्यपरमं मूलमन्त्रत्रयध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महेश्वर्यप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः। अनुष्टुप्छन्द इत्युक्तं महाकालश्च देवता। कूर्जबीजं पराशक्तिस्तारं कीलिकमीरितं। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं। नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं। खट्वाङ्गचर्मधरं देवं
वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु ह्रं मेऽव्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नागलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणे स्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः शंसानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भाषितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य
करस्ताः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। आदित्यहृदये स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपगम्य ब्रवीद्राम मगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वानरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपं नित्यमक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः। पितरो वसवः साध्या अश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः। हरिदश्वः सहस्रार्तिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान्। हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। घनवृष्टिरपां मित्रो विन्ध्यविधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्राशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु
सर्वेषु परमप्रभो एनमापत्सु कृत्स्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयश्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परमहर्षमवाप्नवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरविन्दरीक्ष्य रामम् उदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतोऽपि वस्त्वरेति। श्रीमहाकालकवचं भैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलमन्त्रत्रयध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवे कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप्छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलिकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतिज्ञां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येनसौ मम ह्रींकारं हृदयं पातु ह्रं मेऽव्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके
कूर्चयुगमं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नागलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकम् शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणे स्वपि महाकालः पश्चिमेऽव्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः संसानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति न शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्ध्योष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भाषितं रवौ भूर्जे लिखेद्वर्म स्वयंभूः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत् यस्य कण्ठगतं तस्य करस्ताः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्